अथ श्री महाभारते विराट पर्वणि वैवाहिक पर्वणि षट्षष्ठीतमोऽध्यायः। विराट उवाच, यद्येष राजा कौरव्यः कुन्तीपुत्र युधिष्ठिरः कतमोऽस्यार्जुनो भ्राता भीमश्च कतमो बली नकुलः सह देवो वा द्रौपदी वा यशस्विनी। यदा द्योतेजिताः पार्था न प्राज्ञायन्त ते क्वचित्। अर्जुन उवाच, य एष बल्लवो ब्रूते सुदस्तव नराधिप एष भीमो महाबाहुर् भीमवेगपराक्रमः एष क्रोधवशान् हत्वा पर्वते गन्धमादने। सौगन्धिकानि दिव्यानि कृष्णार्थे समुपाहरत् गन्धर्व एष वैहन्ता कीचकानां दुरात्मनां व्याघ्रान् वृक्षान् वराहांश्च हतवांस्त्रिपुरे तव। यश्चासीदश्वबन्धस्ते नकुलोऽयं परन्तपः गोसङ्ख्यः सह देवश्च माद्रीपुत्रौ महारथौ शृङ्गारवेषाभरणौ रूपवन्तौ यशस्विनौ नानारथसहस्राणां समर्थौ पुरुषर्षभौ। एषा पद्मपला साक्षी सुमध्या चारुहासिनी सैरन्ध्री द्रौपदी राजन् यत्कृते कीचकाहताः। अर्जुनोऽहं महाराज व्यक्तन्ते श्रोत्रमागतः भीमादवरजः पार्थो यमाभ्याञ्चापि पूर्वजः। उषितस्म महाराज सुखन्तव निवेशने अज्ञातवासमुषिता गर्भवास इव प्रजाः। वैशम्पायन उवाच, यदार्जुनेन ते वीराः कथिताः पञ्च पाण्डवाः तदार्जुनस्य वैराटेः कथयामास विक्रमम्। अयं सद्विषतां मध्ये मृगाणामिव केसरी अचरद्रथवृन्देषु निघ्नस्तेषां वरान् वरान् अनेन विद्धो मातङ्गो महानेकेषु नाहतः। हिरण्यकक्षः सङ्ग्रामे दन्ताभ्यामगमन्महीम् अन्येन विजिता गावो जिताश्च कुरवो युधि। अस्य शङ्खप्रणादेन कर्णौ मे बधिरीकृतौ। तस्य तद्वचनं श्रुत्वा मत्स्यराजः प्रतापवान् उत्तरं प्रत्युवाचेदम् अभिपन्नो युधिष्ठिरे प्रसादनं पाण्डवस्य प्राप्तकालं हि रोचये। उत्तराञ्च प्रयच्छामि पार्थाय यदि ते मतम्। उत्तर उवाच, अर्च्याः पूज्याश्च मान्याश्च प्राप्तकालञ्च मे मतम्।
पूजन्तं पूजनार्हाश्च महाभागाश्च पांडवाः। विराट उवाच, अहं खल्वापि संग्रामे शत्रूणां वशमागतः। मोक्षितो भीमसेनेन गावश्च विजितास्तथा। एतेषां बहुवीर्येण यदस्माकञ्जयो मृधे। वयं सर्वे सहामात्याः कुन्तीपुत्रं युधिष्ठिरं प्रसादयामो भद्रन्ते सानुजं पाण्डवर्षभम्। यदस्माभिरजानद्भिः किञ्चिदुक्तो नराधिपः क्षन्तुमर्हति तत्सर्वं धर्मात्मा येष पाण्डवः। वैशम्पायन उवाच, ततो विराटः परमाभितुष्टः समेत्य राज्ञा समयं चकार। राज्यं च सर्वं विससर्ज तस्मै सदण्डकोशं सपुरं महात्मा। पाण्डवांश्च ततः सर्वान् मत्स्यराजः प्रतापवान्। धनञ्जयं पुरस्कृत्य दिष्ट्या दिष्ट्येति चाब्रवीत्। समुपाघ्राय मूर्धानं संश्लिष्य च पुनः पुनः। युधिष्ठिरं च भीमं च माद्रीपुत्रौ च पाण्डवौ। नातृप्यदर्शने तेषां विराटो वाहिनीपतिः। संप्रीयमाणो राजानं युधिष्ठिरमथाब्रवीत्। दिष्ट्या भवन्तः सम्प्राप्ताः सर्वे कुशलिनो वनात्। दिष्ट्या च पारितं कृच्छ्रम् अज्ञातं वै दुरात्मभिः। इदं च राज्यं नः पार्थ यच्चान्यद्वसु किञ्चन। प्रतिगृह्णन्तु तत्सर्वं कौन्तेया अविशङ्कया। उत्तरां प्रतिगृह्णातु सव्यसाची धनञ्जयः। अयं ह्यौपयिको भर्ता तस्याः पुरुषसत्तमः। एवमुक्तो धर्मराजः पार्थमैक्षद् धनञ्जयम्। ईक्षितश्चार्जुनो भ्राता मत्स्यं वचनमब्रवीत्। प्रतिगृह्णाम्यहं राजन् स्नुषान्दुहितरं तव। युक्तश्चावां हि सम्बन्धो मत्स्यभारतसत्तमौ। इति श्रीमहाभारते विराटपर्वणि वैवाहिकपर्वणि षट्षष्ठितमोऽध्यायः।